श्रीमद् रामायणे आदिकाव्ये किष्किन्धाकाण्डे 36 सर्गः। इत्युक्तस्तारया वाक्यम् प्रसृतं धर्मसंहितं मृदुस्वभावः सौमित्रिः प्रतिजग्राह तद्वचः। तस्मिन् प्रतिगृहीते तु वाक्ये हरिगणेश्वरः लक्ष्मणात् सुमहत्रासं वस्त्रं क्लिन्नमिवात्यजत्। ततः कण्ठगतं माल्यं चित्रं बहुगुणं महत् चिच्छेद विमदश्चासीत् सुग्रीवो वानरेश्वरः। स लक्ष्मणं भीमबलं सर्ववानरसत्तमः अब्रवीत् प्रसृतं वाक्यं सुग्रीवः सम्प्रहर्षयन्। प्रणष्टा श्रीश्च कीर्तिश्च कपिराज्यं च शाश्वतं रामप्रसादात् सौमित्रे पुनश्चाप्तमिदं मया। कः शक्तः तस्य देवस्य ख्यातस्य स्वेन कर्मणा तादृशं प्रतिकुर्वीत अंसेनापि नृपात्मजा। सीतां प्राप्स्यति धर्मात्मा वधिष्यति च रावणं सहायमात्रेण मया राघवः स्वेन तेजसा। सहायकृत्यं किं तस्य येन 7 महाद्रुमाः गिरिश्च वसुधा चैव बाणेनैकेन दारिताः। धनुर्विस्फारयाणस्य यस्य शब्देन लक्ष्मणा सशैलाकम्पिता भूमिः सहायैः किं नु तस्य वै। अनुयात्रां नरेन्द्रस्य करिष्येऽहं नरर्षभा गच्छतो रावणं हन्तुं वैरिणं स पुरःसरम्। यदि किञ्चिदतिक्रान्तं विश्वासात् प्रणयेन वा प्रेष्यश्च क्षमितव्यं मे न कश्चिन्नापराध्यति। इति तस्य ब्रुवाणस्य सुग्रीवस्य महात्मनः अभवल्लक्ष्मणः प्रीतः प्रेम्णा चेदमुवाचः। सर्वथा हि मम भ्राता सनाथो वानरेश्वर त्वया नाथेन सुग्रीव प्रसृतेन विशेषतः। यस्ते प्रभावः सुग्रीव यच्यते शौचमीदृशम् अर्हस्त्वं कपिराज्यस्य श्रियं भोक्तुमनुत्तमाम्। सहायेन तु सुग्रीव त्वया रामः प्रतापवान् वधिष्यति रणे शत्रून् अचिरान्नात्र संशयः। धर्मज्ञस्य कृतज्ञस्य सङ्ग्रामेष्वनिवर्तिनः उपपन्नं च युक्तं च सुग्रीव तव भाषितम्। दोषज्ञः सति सामर्थ्ये कोऽन्यो भाषितुमर्हति वर्जयित्वा मम ज्येष्ठं त्वां च वानरसत्तमा। सदृशश्चासि रामेण विक्रमेण बलेन च सहायो दैवतैर्दत्तः
चिराय हरिपुङ्गवा किं तु शीघ्रमितो वीर निष्क्रमत्वं मया सह सान्त्वयस्व वयस्यं च भार्याहरणदुःखितम् यच्च शोकाभिभूतस्य श्रुत्वा रामस्य भाषितम् मया त्वं परुषाण्युक्तः तत्क्षमस्व सखे मम इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 36 सर्गः।